ओम श्री गणेशाय नमः। अथ श्री लक्ष्मीनारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणं भजे। अपार करुणां बोधिम् आपदबान्धवमच्युतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रिधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्त सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात्त्वमेव शरणं मम शङ्खपाणे। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणे। नोपासिता मदमपास्य मया महान्तस् तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणे। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणादहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणे। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणे। दुःखं जरा जननजं विविधाश्च रोगाः काकश्वशोकरजनिर्निरगे च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणे। नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारं तम यच्छसीष निजलोकमिति व्रतं ते तस्मात्त्वमेव शरणं मम शङ्खपाणे। वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदिदिस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणे। आर्तानां दुःखशमने
दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिम् आपदबान्धवमच्युतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। शङ्खचक्रिधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्त सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणे। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे। नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणे। दुःखं जरा जननजं विविधाश्च रोगाः काकश्वशोकरजनिर्निरगे च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे। नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारम् तम यच्छसीष निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे। वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदिदिस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणं भजे। अपार करुणाम्भोधिम्
आपदबान्धवमच्युतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे सुहृदं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे चिदचित् सर्वजन्तूनाम् आधारम् वरदम् परम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे शङ्खचक्रिधरम् देवम् लोकनाथम् दयानिधिम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे पीताम्बरधरम् विष्णुम् विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्त सर्वपापेभ्यः विष्णुलोकम् स गच्छति श्रीहरिशरणाष्टकम् ध्येयम् वदन्ति शिवमेव हि केचिदन्ये शक्तिम् गणेशमपरे तु दिवाकरम् वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस् तस्मात् त्वमेव शरणम् मम शङ्खपाणे नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलम् विपुलम् बलम् वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणम् मम शङ्खपाणे नोपासिता मदमपास्य मया महान्तस् तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनम् च विधिवन्न कृतम् कदापि तस्मात् त्वमेव शरणम् मम शङ्खपाणे दुरवासना मम सदा परिकर्षयन्ति चित्तम् शरीरमपि रोगगणा दहन्ति सञ्जीवनम् च परहस्तगतम् सदैव तस्मात् त्वमेव शरणम् मम शङ्खपाणे पूर्वम् कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयम् परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणम् मम शङ्खपाणे दुःखम् जरा जननजम् विविधाश्च रोगाः काकश्वशोकरजनिर्निरये च पातः त्वद्विस्मृतेः फलमिदम् विततम् हि लोके तस्मात् त्वमेव शरणम् मम शङ्खपाणे नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारम् तम यच्छसीष निजलोकमिति व्रतम् ते तस्मात् त्वमेव शरणम् मम शङ्खपाणे वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदिदिस्त्वमेव तस्मात् त्वमेव शरणम् मम शङ्खपाणे आर्तानां दुःखशमने दीक्षितम् प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणम् भजे अपार करुणाम्भोधिम् आपदबान्धवमच्युतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणम् भजे भक्तानां वत्सलं भक्ति
गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां सर्वलक्षण संयुतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। शङ्खचक्रिधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुतेरपि विभासि यतस्त्वमेकस्तस्मात् त्वमेव शरणं मम शङ्खपाणे। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणं मम शङ्खपाणे। नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात् त्वमेव शरणं मम शङ्खपाणे। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात् त्वमेव शरणं मम शङ्खपाणे। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणे। दुःखं जरा जननजं विविधाश्च रोगाः काकश्वशोकरजनिर्निरये च पातः त्वद्विस्मृतेः फलमिदं विततं हि लोके तस्मात् त्वमेव शरणं मम शङ्खपाणे। नीचोऽपि पापवलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारम् तम यच्छसीष निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे। वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गदिदिस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारम् लक्ष्मीनारायणं भजे। अपार करुणां बोधिम् आपदबान्धवमच्युतम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थम् लक्ष्मीनारायणं भजे। सुहृदं सर्वभूतानां
सर्वलक्षणसंयुतं अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। शङ्खचक्रिधरं देवं लोकनाथं दयानिधिं अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। हस्तेन दक्षिणेन यजम् अभयप्रदमक्षरम् अशेष दुःखशान्त्यर्थं लक्ष्मीनारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मीनारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। श्रीहरिशरणाष्टकम् ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपे स्तुते